नमस्कार। अब आप भी इस मंत्र के द्वारा भगवान जी को पुष्पांजलि अर्पित कर सकते हैं। तो चलिए शुरू। यज्ञेन यज्ञमययन्त देवास्तादे धर्मादे प्रथमन्यसन् ते हनाकम् महिमानः सचन्द यत्र पूर्वे स्ताभ्याः सन्ति देवः राजा ते राजाय प्रसह्यसाहिने नमो वयम् वृषभनाय कूर्महे समे कामान् कामाय मह्यम् कामेश्वरो वृषभनो ददातु कुबेराय वृषभनाय महाराजाय नमः ॐ स्वस्ति साम्राज्यम् भोज्यम् स्वराज्यम् वैराज्यम् पारमेष्ट्यम् राज्यम् महाराज्यमाधिपत्यमयम् समन्तपर्याये यस्यात् सार्वभौमः सार्वायुष्मान्तदा परार्धात् पृथिव्ये समुद्रपर्यन्ताय एकराड इति तदप्येषे श्लोको विगीतो मरुतः परिवेष्टारो मरुतस्य वसनगृहे आविच्य तस्य कामप्रे विश्वे देवाः सभासद इति मन्त्रपुष्पाञ्जलिं समर्पयामि ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्